ज्योतिषा प्रतीक्षेन सह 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 विश्वरूपाणि वासागुंसि विश्वरूपाणि वासागुंसि विश्वरूपाणि वासागुंसि विश्वरूपाणि वासागुंसि विश्वरूपाणि वासागुंसि आदित्यानां निबोधत आदित्यानां निबोधत आदित्यानां निबोधत आदित्यानां निबोधत आदित्यानां निबोधत संवत्सरीणं कर्मफलं संवत्सरीणं कर्मफलं संवत्सरीणं कर्मफलं संवत्सरीणं कर्मफलं संवत्सरीणं कर्मफलं वर्षाभिर्ददतागुंसः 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 अदुःखो दुःखचक्षुरिव अदुःखो दुःखचक्षुरिव अदुःखो दुःखचक्षुरिव अदुःखो दुःखचक्षुरिव अदुःखो दुःखचक्षुरिव तद्मापीतैव दृश्यते तद्मापीतैव दृश्यते तद्मापीतैव दृश्यते तद्मापीतैव दृश्यते तद्मापीतैव दृश्यते शीतेनाउ यथयन्निव शीतेनाउ यथयन्निव शीतेनाउ यथयन्निव शीतेनाउ यथयन्निव शीतेनाउ यथयन्निव रुरुदक्ष इव दृश्यते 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 क्लादयते ज्वलतश्चैव क्लादयते ज्वलतश्चैव क्लादयते ज्वलतश्चैव क्लादयते ज्वलतश्चैव क्लादयते ज्वलतश्चैव शाम्यतश्चास्य चक्षुषी शाम्यतश्चास्य चक्षुषी शाम्यतश्चास्य चक्षुषी शाम्यतश्चास्य चक्षुषी शाम्यतश्चास्य चक्षुषी या वै प्रजा भृद्गृह्यन्ते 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 संवत्सरात्ता भृद्गृह्यन्ते संवत्सरात्ता भृद्गृह्यन्ते संवत्सरात्ता भृद्गृह्यन्ते संवत्सरात्ता भृद्गृह्यन्ते संवत्सरात्ता भृद्गृह्यन्ते याः प्रतिष्ठन्ति याः प्रतिष्ठन्ति याः प्रतिष्ठन्ति याः प्रतिष्ठन्ति याः प्रतिष्ठन्ति संवत्सरेताः प्रतिष्ठन्ति संवत्सरेताः प्रतिष्ठन्ति संवत्सरेताः प्रतिष्ठन्ति संवत्सरेताः प्रतिष्ठन्ति संवत्सरेताः प्रतिष्ठन्ति वर्षाभ्य इत्यर्थः वर्षाभ्य इत्यर्थः वर्षाभ्य इत्यर्थः वर्षाभ्य इत्यर्थः वर्षाभ्य इत्यर्थः